प्रथमोऽध्यायः। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ऋषयः ऊचुः सूत सूत महाप्राज्ञ निगमागमपारग गुरुस्वरूपमस्माकं ब्रूहि सर्वमलापहम्। यस्य श्रवणमात्रेण देहि दुःखाद्विमुच्यते येन मार्गेण मुनयः सर्वज्ञत्वं प्रपेदिरे। यत्प्राप्य न पुनर्याति नरः संसारबन्धनम् तथाविधं परं तत्त्वं वक्तव्यमधुना त्वया। गुह्याद्गुह्यतमं सारं गुरुगीता विशेषतः त्वत्प्रसादाच्च श्रोतव्या तत्सर्वं ब्रूहि सूतनः। इति सम्प्रार्थितः सूतो मुनिर्सङ्घैर्मुहुर्मुहुः कुतूहलेन महता प्रोवाच मधुरं वचः। सूत उवाच शृणुध्वं मुनयः सर्वे श्रद्धया परया मुदा। वदामि भवरोगग्निं गीतां मातृस्वरूपिणीम्। पुरा कैलासशिखरे सिद्धगन्धर्वसेविते तत्र कल्पलता पुष्पमन्दिरेऽत्यन्तसुन्दरे व्याघ्राजिने समासीनं शुकादिमुनिवन्दितम् बोधयन्तं परं तत्त्वं मध्ये मुनिगणं क्वचित् पणम्रवदना शश्वन्नमस्कुर्वन्तमादरात्। दृष्ट्वा विस्मयमापन्ना पार्वती परिपृच्छति।